गोत्रोद्भवस्य इंद्रनामदेकस्य नामदेकस्य अमृतनामदेकस्य ए దేవుడికి దండం ఫోన్ పట్టుకోవద్దు చెప్పండి भूतवनामदिकस्य भुवननामदिकस्य नरेशनामदिकस्य ललितानामदिकस्य ईश्वरनामदिकस्य सहकुटुम्बस्य वैपालपुत्रोद्भवस्य राजूनामदिकस्य राजन्नामदिकस्य प्रसाद राजरेड्डिनामदिकस्य प्रमीलानामदिकस्य सुनीलनामदिकस्य प्रदीप सुनीलनामदिकस्य नवीननामदिकस्य सहकुटुम्बस्य रेचर्ल गोत्रोद्भवस्य लिंगारेड्डिनामदिकस्य भूतमनामदिकस्य राजेन्द्रनामदिकस्य लक्ष्मीनामदिकस्य शिवानीनामदिकस्य शशिवानीनामदिकस्य सहकुटुम्बस्य చెప్పమ్మా అందరి చిట్టి ఇచ్చి అందరి గోత్రం విశాఖ గోత్రోద్భవस्य లక్ష్మీనామదికस्य मारुतिनामदिकस्य पुष्पानामदिकस्य भानुनामदिकस्य मणिकान्तनामदिकस्य नरेशनामदिकस्य लावण्यानामदिकस्य मुरलीनामदिकस्य स्वातिनामदिकस्य अंतेना सहकुटुम्बस्य रमेशनामदिकस्य मंजुलानामदिकस्य हर्षितनामदिकस्य वसन्तनामदिकस्य सहकुटुम्बस्य चिपम रेचर्ल गोत्रोद्भवस्य राजारेड्डिनामदिकस्य राजूनामदिकस्य अजयनामदिकस्य अन्वितानामदिकस्य महन्यानामदिकस्य युहन्यानामदिकस्य सहकुटुम्बस्य चिरुकुल गोत्रोद्भवस्य राजारेड्डिनामदिकस्य असूयनामदिकस्य रसज्ञानामदिकस्य रश्मितानामदिकस्य राहुलनामदिकस्य सहकुटुम्बस्य शशापगोत्रोद्भवस्य रविनामदिकस्य उमानामदिकस्य राजनामदिकस्य शिवतेश्वरनामदिकस्य इष्टवेलनामदिकस्य सहकुटुम्बस्य అందరూ వచ్చినాయి కదమ్మా అమ్మ అనుకోండి ఊరగౌరం सिद्धेश्वर भगवान की जय। माता अन्नपूर्णेश्वरी माता की जय। मंत्रेषु ओम सिद्धेश्वर स्वामी भगवान की जय। पवन सुत हनुमान की जय। रामाय रामभद्राय रामचंद्राय वेदसे रघुनाथाय नाथाय सीताय पतये नमः। सर्वमंगलमांगल्ये शिवे सर्वदासादिके शरण्ये त्र्यंबके गौरी नारायणि नमोस्तुते। प्रणो देवी सरस्वती वाजेर्वाजनेवते धीनामविद्रेवतो। ओम गुरवे सर्वलोकानां विजिते भवरोगिणां निधे सर्वविद्यानां दक्षिणामूर्तये नमः। शोषंभोराज्ञया प्रवर्तमानस्य देवब्राह्मणः द्वितीय परार्धे श्वेतवराहः पुरुत्रे शुभायने शुभ नक्षत्रे शुभ योगे शुभ कर्णे योग विशिष्टायां श्री भगवान की जय। हिरण्यपात्र
मधुपूर्णं ददाति मधुभ्योजामिति एकदेव यजमानस्य आयुषं तेजो ददाति राजा रामचंद्र भगवान की जय पवन सुत हनुमान की जय लक्ष्मण महाराज की जय ओम नमः शिवाय ओम नमः शिवाय चलो भजन बोलो नाथ सिद्धेश्वर भगवान की जय सीतारामचंद्र भगवान की आरोग्य ऐश्वर्य अभिवृद्ध्यर्थम
అమ్మా నడు నడు అమ్మకి మధ్యలో కూర్చున్నానే నీ ఎంత అడి తిరిగిపోయి ఇట్లా ఇట్లా తిరిగిపోయి గంగమ్మ గారు ఇట్లా పెట్టారు ఇంకా పక్కన నిబంధన పెట్టకండి ప్రశాంతం వినొచ్చు. అన్నం ఎంత అవసరమైనంత వేసుకోండి. మీకు అవసరమైనంత మాత్రమే అన్నం పెట్టించుకోండి. దయచేసి మంచిది